प्रवृत्तम्। एतदेव महाभारते अस्ति। सुमेरुपर्वते एकदा सर्वे देवासुराः मिलिताः। ते कथं वयम् अमृता भवितुम् अर्हाः। तदर्थं तु ते विचारं कृतवन्तः। तदानीं ब्रह्मणः उपदेशात् ते समुद्रमन्थनं कृत्वा अमृताहरणाय निश्चयं चक्रुः। ते देवासुराः निश्चयं चक्रुः अमृताहरणाय, यतः अमृतपानेनैव ते अमरा भवितुम् अर्हन्ति। कथं समुद्रमन्थनं तदा भवेत्, यतः समुद्रगर्भे एव अमृतम् अस्ति। परन्तु कथं मन्थनं समाधेयम्। तदानीं ब्राह्मणः चतुर्मुख ब्राह्मण उपदेशात् सागरमन्थनं ते आरब्धवन्तः। तदा मन्दरपर्वतः मन्थनदण्डरूपेण वासुकी द्वारा समुत्पाटितः। वासुकी सर्पराज वासुकी सर्पाणां वासुकीश्चास्मि श्री भगवता श्री कृष्णेन उक्तं गीतायां। स सर्पराज वासुकी समुत्पाटितवान् मन्दरपर्वतं। स पर्वतः मन्दरपर्वतः समुद्रगर्भे स्थापितः। तत्र कूर्मपृष्ठे महाकाय कूर्मपृष्ठे कूर्मरूपं कृत्वा पृथिवीम् एतत् मन्दरपर्वतं स विष्णुनारायणः आस्थितवान्। अस्मादेव कारणात् कूर्मपृष्ठे इत्युच्यते। कूर्मपृष्ठे स मन्दरपर्वतः आसीत्। मन्थनदण्डरूपेण स मन्दरपर्वतः तत्र संस्थापितः। तदा वासुकी तत्र मन्थनरज्जुरूपेण प्रकल्पितः। वासुकी सर्पराज वासुकी तत्र मन्थनरज्जुरूपेण कल्पिता तैः देवासुरैः। स देवताः तस्य सर्पस्य वासुकेः लाङ्गुलं धृत्वा तु मन्थनं कृतवन्तः। तथा ते असुराः तस्य आस्यभागं मुखं धृत्वा तस्य मन्दरपर्वतस्य मन्थनं कृतवान्। मन्दरपर्वतद्वारा समुद्रस्य मन्थनं कृतवान्। एतदेव तत्र वर्णितमस्ति महाभारते स्वागरमन्थन वर्णनकाले। बहुवर्षाणि यावत् मन्थनपर्व प्रचलितम्। तदनन्तरं सागरगर्भात् विविधपदार्थानां तु समुद्भवः अभूत्। तत्र आदौ दुग्धं तथा घृतं समुद्भूतम्। समुद्र क्षीरसमुद्र इति कथ्यते। क्षीरस्य दुग्धस्य समुद्भवः प्रथमतः अभूत्। तदनन्तरं घृतस्य आज्यस्य समुद्भवः अभूत्। तत्र वर्णितम् एवमेव अस्ति। परन्तु ब्रह्मणः उपदेशात् ते देवासुराः उभये देवासुराः पुनरपि मन्थनकर्मणि निरता आसन्। यतः तेषां लक्ष्यम् अभीष्टमासीत् अमृतम्। अतएव ते पुनरपि सागरमन्थने प्रवृत्ताः। तदनन्तरम् एकैकशः बहूनां पदार्थानां समुद्गमः अभवत्। तत्र लक्ष्म्याः, तदनन्तरं सोमदेवस्य चन्द्रमस समुद्भवः जातः। तदनन्तरम् उच्चैश्रवाहयः अश्वः सागरगर्भात् एव प्रादुरभूत् इति कथ्यते। तदनन्तरम् अमृतपात्र हस्तः धन्वन्तरिः प्रादुर्भूतः। तदनन्तरम् ऐरावतस्य गजराज ऐरावतः तस्य प्रादुर्भावः अभूत्। इदानीं लक्ष्मीः, देवी लक्ष्मीः तथा अमृतं केषां स्वादिकारे स्यात्। तदर्थं तु देवासुराणां मध्ये
विरोध समुत्पन्न केषामधिकारे एतत् अमृतं स्यात्। अमृतलाभार्थम एव सर्वे यत्नपरा अभवन्। इदानीं कस्य अधिकारे अथवा केषाम् अधिकारे एतत् अमृतं स्यात्, के अमृतपानं कृत्वा अमृता भवेयुः, तद्विषये तु विरोध समुपस्थितः। तदानीं नारायण मोहिनीरूपेण आविर्भूय अमृतपात्रम् आचित्य नीत्वा देवेभ्यः दत्तवान्। देवेभ्यो ददौ तत् अमृतपात्रं नारायण तेभ्यो आचित्य असुरेभ्यो आचित्य देवा अमृतपानं कृत्वा अमरा अभूवन्। तदानीं तु सर्वे जानन्ति भवन्तः, असुरेषु कश्चन राहुनामकः कश्चन दानवः तदानीं देवच्छद्मना तत्रागत्य अमृतपानं कर्तुम् आरब्धवान्। यावत् अमृतं तस्य कण्ठपर्यन्तं गतम्, तदानीं सोमः चन्द्रः तथा सूर्यः तत् विष्णवे निवेदितवान्। तस्य राहोः एतत् अन्याय्यं कर्म अपकर्म तस्मै नारायणाय निवेदितवान्। नारायणस्तु सुदर्शनचक्रद्वारा तस्य शिरश्छेदं कृतवान् राहुः। ततः प्रभृति एव तस्मात् कालादेव राहुना सह चन्द्रस्य तथा सूर्यस्य वैरभावशत्रुत्वम् अस्मादुः कारणात् पौराणिकदृष्ट्या अस्माभिः स्वीक्रियते यत् अन्तरा राहुना चन्द्रस्य तथा सूर्यस्य ग्रासो भवति, यत् ग्रहणमिति कथ्यते। एतत्तु महाभारतादिग्रन्थेषु एतादृशम् आख्यानम् अस्ति। भवतु अस्माभिः आलोचितं ऐरावतकुलोद्भवः स चतुर्दन्तः, न तु सामान्यगजः। यतः सामान्यतः गजेषु दन्तद्वयं दृश्यते, परन्तु अत्र दन्तचतुष्टयं चतुर्दन्तः अयम् ऐरावतकुलोद्भवः स गजः आसीत्। नानातीर्थोदकैः पूर्णा स्वर्णकुम्भा सहस्रशः स्थाप्यन्ताम्। एकादश श्लोके यत् स्थाप्यन्ताम् इति क्रियापदम् अस्ति, तेनैव सह स्वर्णकुम्भाः पूर्णाः इत्यस्य अन्वय स्वर्णकुम्भाः इति विशेषणपदं तस्य विशेषणरूपेण विशिष्यपदं तस्य विशेषणरूपेण पूर्णाः इति अस्ति। तेन सह एव स्थाप्यन्ताम् इति पदस्य सम्बन्धः अन्वयः। तथा नवव्याघ्रचर्माणि त्रीणि चानय। त्रीणि नवव्याघ्रचर्म नाम व्याघ्रचर्म। व्याघ्रशब्दात् अण्प्रत्यय वैयाघ्र इति भवति। श्वेतच्छत्रं रत्नदण्डं मुक्तामणिविराजितं दिव्यमाल्यानि वस्त्राणि दिव्यान्याभरणानि च आनय। आनय इति क्रियापदेन सह एतेषां सर्वेषां पदानाम् अन्वयः। श्वेतच्छत्रं रत्नदण्डं मुक्तामणिविराजितं। श्वेतच्छत्रम् इत्यस्य विशेषणं। तस्य श्वेतच्छत्रस्य दण्डं तु रत्नमयं दण्डं। छत्रे दण्डम् अवश्यमेव स्यात्, अन्यथा छत्रधारणम् आतपत्रधारणं न सम्भवति। अतएव दण्डयुक्तं छत्रम् अवश्यमेव स्यात्, परन्तु एतत् छत्रं रत्नदण्डं रत्नमयदण्डयुक्तं मुक्तामणिविराजितं। मुक्तामणिविराजितं तत्र दण्डे न केवलं रत्नमयं, तत्र मुक्तामणिविराजितं दण्डे स्यात्। तथा दिव्यमाल्यानि वस्त्राणि दिव्यान्याभरणानि च। दिव्यानि आभरणानि अलङ्काराः तथा दिव्यमाल्यानि
अलौकिक माल्यानि न तु लौकिक माल्यानि लोके यानि माल्यानि प्रायशः दृश्यन्ते सामान्य माल्यानि दृश्यन्ते न तु तानि माल्यानि यतः परमेश्वरस्य रामचन्द्रस्य अभिषेककर्म भविष्यति अस्मादेव कारणात् तथैव दिव्यमाल्यानाम् अत्र समायोजनं भवतु दिव्यमाल्यानि तथा वस्त्राणि दिव्यानि आभरणानि च तथा मुनयः सत्कृतास्तत्र तिष्ठन्तु कुशपाणयः मुनयः सत्कृतास्तत्र एतेषां दिव्यवस्त्राणां तथा दिव्यानाम् आभरणानाम् आनयनं प्रति कारणं यद् मुनयः यत्र समागता भविष्यन्ति तेषां समादरः एतैरेव द्रव्यैः भवेत् तेषां वर्णं तेषां सम्माननम् अर्हणम् एतैरेव दिव्यैः द्रव्यैः भविष्यति इत्यस्मात् कारणात् एव एतेषां दिव्यपदार्थानाम् आनयनार्थं स वशिष्ठ महर्षि वशिष्ठ तस्मै सुमन्त्राय आदेश मुनयः सत्कृतास्तत्र तिष्ठन्तु कुशपाणयः पवित्रं द्रव्यमेव कुश शास्त्रेषु कुशस्य पवित्रता बहुधा एव स्वीकृता एतत्तु अन्यथा प्रोक्षणादि द्वारा कुशस्य पवित्रता न विधातव्या इति तु स्पष्टम् उक्तम् कुशस्तु स्वयमेव पवित्रः यथा गंगाजलं शुद्धिं न अपेक्षते यथा अनल अग्नि शुद्धिं नापेक्षते एवं कुशोऽपि कुशपत्राणि अपि शुद्धिं नापेक्षन्ते यथा स्वयमेव शुद्धरूपं कुशपत्रम् अतएव कुशपाणयः एतत् पवित्रं कर्म इदानीं समाचर्यते अतएव ते मुनयः सत्कृतास्तन्त अत्र कुशपाणयः तिष्ठन्तु रामचन्द्रस्य अभिषेककाले पवित्र कुशान् हस्ते आदाय अत्र तिष्ठन्तु तथा नर्तक्य बालमुख्याश्च गायका वेणुकास्तथा नानावादित्रकुशला वादयन्तु नृपाङ्गने अत्र नर्तक्य नर्तकी शब्दात् प्रथमावलोचने नदी शब्दवत् नर्तक्य बालमुख्याश्च बालेषु बालाङ्गणासु ये मुख्याः ते अत्र आगच्छन्तु तथा गायकाः वेणुकास्तथा ये गानं कर्तुमर्हा गायकाः वेणुवादने ये समर्थाः ते वेणुवादका वंशीवादका एव वेणुकात्र इत्युक्तम् तथा नाना वादित्रकुशला वादित्रं नाम वाद्ययन्त्रं वाद्ययन्त्र वादने ये कुशलाः निपुणाः तेऽपि अत्र समागच्छन्तु ते वादयन्तु तेषां वाद्ययन्त्राणि ते वादयन्तु अस्मिन् नृपाङ्गने तथा हस्त्यश्वरथपदातः बहिस्तिष्ठन्तु सायुधाः नगरे यानि तिष्ठन्ति देवायतनानि च बहिस्तिष्ठन्तु हस्त्यश्वरथपदातः हस्ति अश्वरथपदातः तत् सैन्याः ये पदाताः पद्भ्याम् अतति नाम गच्छति पद्भ्याम् अटन् धावन् गच्छन् ये युद्धं कुर्वन्ति तेव पदातः अथवा पदातयः पदाति शब्दस्यापि प्रयोगो अस्ति पदात शब्दस्य अत्र तु प्रयोगो कृतः तथा पदाति शब्दस्यापि प्रयोगो दृश्यते स पदातः नाम पद्भ्यां ये युद्धं कुर्वाणः विद्यन्ते तेव पदाताः तथा रथारोहिण ये योद्धारः ये सैनिकाः तथा अश्वारोहिण ये सैनिकाः तथा गजारोहिण सैनिकाः एतदेव अत्र हस्त्यश्वरथपदातः इत्यनेन उक्तम् एतादृशाः सैनिकाः अत्र तिष्ठन्तु यथा दृश्यन्ते प्रजातन्त्र दिवस
समुदयापन काले तत्र अस्माकं भारतवर्षस्य राजधान्यां दिल्ली नगर्याम् एवं दृश्यते यदा गणराष्ट्रस्य राष्ट्रपति महोदय समागच्छति तदानीन्तने काले तु एते सर्वे दृश्यन्ते। अश्वारोहिणः दृश्यन्ते तथा पदाताः दृश्यन्ते। हस्त्यारोहिण गजारोहिण तु इदानीन्तने काले रथारोहिणोऽपि इदानीन्तने काले न दृश्यन्ते। सम्माननार्थम् एवं क्रियते। बहिस्तिष्ठन्तु ते सर्वे सैनिकाः बहिस्तिष्ठन्तु राजाङ्गणस्य प्रासादात् बहिः तिष्ठन्तु सायुधाः आयुधैः सह अस्त्रैः सह। आयुध शब्दस्य तु पुंसि यथा प्रयोगो भवति तथा नपुंसकलिङ्गेऽपि तस्य प्रयोगो दृश्यते। आयुध्यते अनेन इति आयुध आयुधं वा समर साधनम् एव आयुधम्। अतएव आयुधैः सह सायुधाः ते हस्त्यश्वरथपदाः बहिस्तिष्ठन्तु। अत्र प्रासादात् बहिः राजप्रसादात् बहिः ते तिष्ठन्तु। तदनन्तरमस्ति 14 श्लोकस्य द्वितीये पादे नगरे यानि तिष्ठन्ति देवतायतनानि च देवतायतनानि देवतानाम् आयतनानि नाम मन्दिराणि देवतानां मन्दिराणि यत् देवतानाम् उपासना भवति तदेव देवतायतनम्। यथा विद्यायतनम् यथा विद्यायाः अभ्यासचर्चा वा भवति तद्यथा विद्यायतनम् इति कथ्यते। देवतायतनम् इत्युक्ते तु मन्दिरम्। यत्र तत्र मन्दिरेषु देवतानां सपर्या पूजा विधीयते। देवतानाम् आयतनं ते तत्र निवसन्ति ते तत्र प्रतिष्ठापिता भवन्ति। अतएव प्रत्यहं तत्र पूजादिकं क्रियते। अतएव तानि देवायतनानि इति कथ्यन्ते। यानि देवायतनानि नगरे सन्ति तिष्ठन्ति तेषु प्रवर्ततां पूजा नानाबलिभिरावृता। यद्यपि 14 श्लोक अत्रैव अन्तं गतः नगरे यानि तिष्ठन्ति देवतायतनानि च, परन्तु तस्य अन्वयः परस्मिन् 15 श्लोके यदस्ति प्रथमे चरणे प्रथमे भागे तेन सह नगरे यानि तिष्ठन्ति देवतायतनानि च तस्य अन्वयः। तेन सह एतस्य 15 श्लोकस्य प्रथमे भागे यदस्ति तस्य अन्वयः तेषु प्रवर्ततां तेषु देवतायतनेषु पूजा प्रवर्ततां पूजारम्भो भवतु। कीदृशी पूजा? नानाबलिभिरावृता। नानाबलिभिरावृता नाम बलियुक्ता। यत्र पूजासु विविध बलयः उपहाराः देवताभ्य दीयन्ते। विविधानि उपचाराणि विविध उपचाराः देवेभ्य दीयन्ते। एतदेव प्रोक्तं नानाबलिभिरावृता। पूजार्थं नैवेद्यार्थं यद्दीयते स बलिरिति कथ्यते। बलि नाम पूजोपहारः कश्चन उपचारः। अतएव शास्त्रेषु देवतायै निवेदनाय ये बलयः यानि पूजाद्रव्याणि निर्दिष्टानि तेषाम् अत्र निवेदनं भवतु। रामचन्द्रस्य राज्याभिषेकं यौवराज्ये अभिषेकम् उपलक्ष्य अयमेव निर्देशः राजपुरोहितस्य वसिष्ठस्य मन्त्रिसत्तमं सुमन्त्रं प्रति। राजानः शीघ्रमायान्तु नानोपायनपाणयः। न केवलमेतत् देवता पूजा भवेत्। ये दशरथस्य अधीनस्था राजानः आसन् तेषामपि अत्र समागमनं भवतु। एतत् स वसिष्ठ महर्षि वसिष्ठ राजपुरोहित वसिष्ठः आदिशति तस्मै सुमन्त्राय शीघ्रमायान्तु राजानः नानोपायनपाणयः। येषां हस्तेषु
नाना उपायनानि उपहाराः स्युः। उपायनं नाम उपहारः। उपहारहस्तयः उपहारपाणयः ते राजानः अधीनस्थाः राजानः सर्वे समागच्छन्तु शीघ्रमायान्तु इत्यादिश्य मुनिश्रीमान् सुमन्त्रं नृपमन्त्रिणम्। श्रीमान मुनि श्रीपंडित मुनि यदा वशिष्ठ ब्रह्मवित्सु वरिष्ठः स परम ज्ञानी अस्मादेव कारणात् स श्रीमान मुनि इत्युक्तम्। श्रीमान मुनि सर्वे मुनयः श्रीमन्तः किन्तु अस्य तु वशिष्ठस्य वैशिष्ट्यं तु अन्येभ्यः भिन्नं विलक्षणोऽयं मुनि वशिष्ठः। अतएव तस्य विशेषणरूपेण अत्र श्रीमान् इति उक्तम्। श्रीमान् मुनि सुमन्त्रं नृपमन्त्रिणम् आदिश्य इति आदिश्य एतत् आदिश्य यत् पूर्वम् उक्तं तत् आदिश्य एतेषां पदार्थानाम् अत्र समाहरणं भवेत्। एते राजानः अत्र आगच्छेयुः तथा ब्राह्मणाः कुशहस्ताः अत्र सर्वे तिष्ठन्तु। एतत् सर्वम् आदिश्य स महर्षि वसिष्ठः कं सुमन्त्रं नृपमन्त्रिणं नृपस्य दशरथस्य मन्त्रिणम् एतत् सर्वम् आदिश्य स्वयं जगाम भवनं राघवस्यातिशोभनम्। राघवस्य भवनं राघवस्य नाम अत्र रामचन्द्रस्य। रघुकुलान्वय रत्नदीपः रामचन्द्र विषये उच्यते। रघुकुलस्य दीपस्वरूप रत्नस्वरूप अयं रामचन्द्रः स एव अत्र राघवः। स राघवस्य अतिशोभनं भवनं स्वयं जगाम। राघवस्य अतिशोभनं भवनम् अत्यन्तं शोभनं भवनं मनोरमं भवनं यत्र राघव श्रीरामचन्द्रः अवतिष्ठते राजप्रासादमध्ये एकस्मिन् रमणीय भवने यत्र श्रीरामचन्द्रः अवस्थानं करोति अवतिष्ठते तत्र स स्वयमेव जगाम। यद्यपि राजपुरोहितः ब्रह्मविद् वरिष्ठः तथापि रामचन्द्रसविधे स स्वयं गतवान्। एतत्तु न रामचन्द्र तत्सकाशम् आगतवान्। अत्र कारणं तु पश्चात् अत्र ज्ञापयिष्यते। यद्यपि कुलपुरोहित ब्रह्मविद् वरिष्ठः स वसिष्ठः परन्तु स स्वयं जानाति रामचन्द्रस्य स्वरूपं साक्षात् परब्रह्म इति। अस्मादेव कारणात् स ब्रह्मिष्ठः सन्नपि स्वयमेव रामचन्द्रसकाशं तद्भवनं गतवान्। स्वयं जगाम भवनं राघवस्यातिशोभनं रथमारुह्य भगवान् वसिष्ठो मुनिसत्तमः त्रीणि वक्षाण्यतिक्रम्य रथात् क्षितिमवातरत्। कुत्र जगाम उच्यते वसिष्ठः पुनरपि मुनिसत्तमः इति विशेषणं वसिष्ठस्य। मुनिषु अग्रगण्योऽयं सत्शब्दात्तम प्रत्यये सत्तम इति श्रेष्ठ इति। पुनरपि कथ्यते भगवान् अयं वसिष्ठः भगवान्। भगवान् इत्युक्ते न परमेश्वर परन्तु भगवान् इत्यस्य अर्थः उत्पत्तिं च विनाशं च भूतानाम् आगतिं गतिं वेत्ति विद्याम् अविद्यां च स वाच्यो भगवान् इत्युक्तम् अस्माकं शास्त्रे। भगवान् इत्युक्ते षडैश्वर्य सम्पन्नः भगवान् इति कथ्यते। भग इत्युक्ते तु यत् अस्माभिः पूर्वं बहुवारम् आलोचितं तथा एतानि ऐश्वर्याणि तस्य षण्णां भगो इति रणा ऐश्वर्यस्य वीर्यस्य इत्यादिकं षड्विधमस्ति। एतदेव भगो इति कथ्यते। तथा उत्पत्तिं च विनाशं च भूतानाम् आगतिं गतिम्। उत्पत्तिं भूतानाम् उत्पत्तिं कथं भूतानां सृष्टिः भवति कथं भूतानां विनाशो भवति भूतानाम् आगति कर्मफल नियमान् अनुसृत्य कथं तेषां देहधारणम् अस्मिन् जगति तले भवति तथा कर्मफलावसाने
कुत्र तेषां गतिर्भवेत्, कस्यां योनौ तेषां जन्म धारणं भवेत्, गतिर्भवेत्, तत्सर्वं यो जानाति सोऽपि भगवान् इति कथ्यते। सतः परमेश्वर तु जगतः स्रष्टा, जगतः पालयिता, जगतः संहर्ता, परन्तु स परमेश्वर, स भगवान् स एव भगवान् यत् उत्पत्तिं च विनाशं च जानाति, तत्त्वदर्शी एव भगवान् इति आख्यायते। यथा भगवान् शंकराचार्यः, शंकराचार्य तु न परमेश्वर रूपेण स्वीक्रियते, परन्तु स भगवान् इति कथ्यते। भगवान् सूत्रकारः, यथा व्यासः बादरायणः ब्रह्मसूत्राणां रचयिता, परन्तु तस्यापि विशेषण रूपेण भगवान् शब्दस्य प्रयोगो दृश्यते। एतेन एतदेव अवगन्तव्यं यत् अत्र वशिष्ठं प्रति भगवान् शब्दस्य यः भगवान् इति विशेषणस्य यः प्रयोगः कृतः, तस्यार्थस्तु स उत्पत्तिं च विनाशं च इति भगवान् सवाच्यो भगवान् इति इत्यस्मिन् पद्ये यदुक्तं स एव अत्र अर्थः। स तु न परमेश्वर, परमेश्वरार्थे अत्र भगवान् शब्दस्य प्रयोगः न क्रियते। गौरवार्थे सम्मानार्थं यतः स तत्त्वदर्शी, एतदेव सूचयितुम् अत्र भगवान् शब्दस्य प्रयोगः कृतः। रथमारुह्य भगवान् वसिष्ठो मुनिसत्तमः त्रीणि कक्षाण्यतिक्रम्य रथात् क्षितिमवातरत्। स भगवान् वसिष्ठः रथात् यदा रथस्थः सन्, रथारूढः सन्, स रामचन्द्रस्य भवनं गतवान्। अतः भवनं प्राप्य स रथात् अवातरत्। त्रिधातु अतरत् लम्लकारे, एतत्तु सामान्यतः सर्वे जानन्ति। यदा वम् धातुतः अगच्छत् इति भवति लम्लकारे, एवमेव त्रिधातुतः अतरत् इति। तत्पूर्वम् अव इति उपसर्गः, अतएव आहत्य सन्धौ अवातरत् इति नाम अवतीर्णः, अवतरणं कृतवान् रथतः। स क्षितिम् अवातरत् नाम भूमिम् अवतीर्णः, रथस्थः स गतवान्। अतएव रामचन्द्रस्य कक्षं प्रविश्य कक्षम् आगत्य स तु रथात् अवतीर्ण अभवत्। क्षितिम् अवातरत्। त्रीणि कक्षाण्यतिक्रम्य, यदा कक्षत्रयम् अतिक्रम्य एव रामचन्द्रस्य भवनं प्राप्तव्यम्। अस्मादेव कारणात् त्रीणि कक्षाणि अतिक्रम्य यदा तस्य रथः रामचन्द्रस्य भवनसम्मुखं समागतम्, तस्मिन्नेव क्षणे स राकुलपुरोहित वसिष्ठः तस्मात् रथात् अवतीर्णः। अन्तः प्रविश्य भवनं स्वाचार्यत्वादवारितः गुरुम् आगतमाज्ञाय रामस्फूर्णं कृताञ्जलिः। तदनन्तरं किमभवत्? यदा स तत्र अवतीर्णः तदा किमभवत्? तत्पूर्वं तस्य पुनरपि वसिष्ठस्य महर्षेः विशेषणमेकं प्रदत्तमत्र स्वाचार्यत्वात् अवारितः। केनापि स न वारितः, केनापि स न अवरुध्यते। यद्यपि राजप्रासादोऽयं राजभवनमिदं, तथापि केनापि स वसिष्ठः स तु न राजगृहनिवासी न तु राजप्रासादनिवासी। यः न राजप्रासादनिवासी तस्य तु वारणं भवति, राजप्रासादगमनात् स वार्यते। एतदेव अस्माभिः ज्ञायते। परन्तु अत्र महर्षिस्त्वं कथं स राजप्रासादं गच्छेत्? अत्र कारणमुक्तम् अवारितः आसीत् स सर्वत्र। कुतः? आचार्यत्वात्। तद्वंशस्य रघुवंशस्य आचार्यत्वात्, यतस्य रघुवंशस्य आचार्यपदवीम् अलङ्कृतवान्, अस्मादेव कारणात् केनापि स वारितः अभवत्, केनापि स न निरुध्यते। अन्तः प्रविश्य भवनं गुरुमागतमाज्ञाय रामस्फूर्णं कृताञ्जलिः। अन्तः प्रविश्य भवनम् आगतं गुरु, यतः स तस्मात् रथात् अवतीर्णः। तदनन्तरं स्वयमेव अटन् स रामचन्द्रस्य
भवनस्य अन्तः समागतवान् तं समागतं मुनिं दृष्ट्वा अत्र तो अस्ति आज्ञाय नाम ज्ञात्वा यतः स स्वयमेव महर्षि वसिष्ठः तत्र समागतः रामचन्द्रः प्रत्यक्षीकृतवान् दृष्टवान् यत् अयं कुलपुरोहितः परमज्ञानी वसिष्ठः महर्षि समागतः अतः एतत् आज्ञाय नाम ज्ञात्वा आयति उपसर्गः अस्ति तदनन्तरं ज्ञाधातोः ल्यपि एवं भवति सर्वे जानन्ति भवन्तः आज्ञाय नाम विज्ञाय ज्ञात्वा रामस्तूर्णं कृताञ्जलिः स्तूर्णं नाम शीघ्रं रामः कृताञ्जलिः सन् किं कृतवान् प्रत्युद्गम्य नमस्कृत्य दण्डवत् भक्तिसंयुतः स्वर्णपात्रेण पानीयम् आनिनायाशु जानति तं दृष्ट्वा सहसा तम् आगतं दृष्ट्वा वसिष्ठम् आगतं दृष्ट्वा रामचन्द्र चकितः सञ्जातः यतः स वसिष्ठः ब्रह्मविद् वरिष्ठः कुलपुरोहितः वंशाचार्यः अस्मादेव कारणात् तं समागतं दृष्ट्वा सपद्येव झटित्येव स कृताञ्जलिः अभवत् तस्य सम्माननार्थं तं प्रति समादरं प्रदर्शयितुं श्रद्धां प्रदर्शयितुं सतूर्णं शीघ्रमेव अनतिविलम्बेन कृताञ्जलिः अभवत् गुरुम् आगतम् आज्ञाय कृताञ्जलिः अभवत् तदा प्रत्युद्गम्य नमस्कृत्य प्रति उद्गम्य तस्मात् स्थानात् स्वासनात् उत्थाय किञ्चित् अग्रतः गत्वा तस्य समादरं कृतवान् एतत् समादरणम् एव प्रत्युद्गमनम् इति कथ्यते प्रति उद्गम्य उत्थाय यत्र स आसीनः आसीत् तस्मात् स्थानात् उत्थाय तं समागतं मुनिपुङ्गवं मुनिसप्तमं दृष्ट्वा स स्वयमेव किञ्चित् अग्रतः गतवान् गत्वा कृताञ्जलिः सन् तस्य समादरं कृतवान् एतदेव प्रत्युद्गमनम् प्रत्युद्गम्य नमस्कृत्य दण्डवत् भक्तिसंयुतः स रामचन्द्रः प्रत्युद्गम्य तं नमस्कृत्य दण्डवत् साष्टाङ्गप्रणिपातः इति अस्माभिः कथ्यते साष्टाङ्गप्रणिपातः अष्टाङ्गयुक्तः प्रणिपातः अष्टौ अङ्गानि यस्मिन् प्रणिपाते प्रणामे वा अस्ति स प्रणाम साष्टाङ्गप्रणाम इति कथ्यते तत्र जानुद्वयम् एकमङ्गम् पादद्वयम् एकमङ्गम् हस्तद्वयम् एकमङ्गम् तथा उरः वक्षः नाम एकमङ्गम् तथा मस्तकं नाम अपरम् एकमङ्गम् तथा दृष्टि इति एकमङ्गम् तथा वाक् इति अपरम् अङ्गम् तथा मनः एवम् आहत्य अष्टौ अङ्गानि यत्र प्रणामे उपयुज्यन्ते स प्रणाम एव साष्टाङ्गप्रणाम साष्टाङ्गप्रणिपात इति कथ्यते अष्टौ अङ्गानि यत् अस्माभिः आलोचितम् इदानीम् उक्तं तानि एव अष्टौ अङ्गानि तत् दृष्टिरपि अङ्गत्वेन कल्प्यते यतः यस्मै प्रणिपातः क्रियते निवेद्यते स अवश्यमेव प्रत्यक्षीकरणीयः तं प्रति दृष्टिम् अविधाय प्रणामः न भवितुम् अर्हति यं प्रणमामि अदृष्ट्वा प्रणमामि एतत् न कथमपि भवितुम् अर्हति अतएव अङ्गेषु दृष्टिरपि ग्राह्यते तथा मनः अपि यस्मै प्रणतिः निवेद्यते तस्मै मम मनः अवश्यमेव स्यात् मम मनः तत् युक्तम् अवश्यमेव स्यात् मनसि अन्य चिन्ता अत्र तु प्रणामनिवेदनम् एवं न भवितुमर्हति यस्यै देवतायै प्रणामः निवेद्यते तां प्रति मनसः योगः अवश्यमेव स्यात् तदेव अष्ट अङ्गसु मनः अपि स्वीक्रियते तथा भागति भागीन्द्रियम् अपि यतः प्रणामनिवेदनकाले प्रणाममन्त्रस्य उच्चारणमपि शास्त्रेषु विहितम् यतः शिवस्य प्रणामकाले शिवं प्रति प्रणामनिवेदनकाले शिवस्य प्रणाममन्त्रः यः अस्ति
नमस्तुभ्यं विरूपाक्ष नमस्ते दिव्य चक्षुषे इत्यादि मंत्राणां तु समुच्चारणं भवति। अतएव अष्ट अंगसु वागपि अंगत्वेन परिगण्यते। अत्र कथ्यते एतद्विहाय तु पंचांग प्रणामः सामान्यतः अस्माभिः निवेद्यते। जानुपृष्ठमहीतवत्सम् अस्माभिः सामान्यतः प्रणामः निवेद्यते, तो पंचांग प्रणाम इति कथ्यते। अत्र तु रामचन्द्रः तं मुनिपुङ्गवं दृष्ट्वा साष्टांग प्रणिपातं कृतवान्। नमस्कृत्य दण्डवत्, अयमेव प्रणामः दण्डवत् इति कथ्यते। दण्डः यथा भूमौ संलग्नो तिष्ठति, दण्डः यथा भूमौ संलग्नो तिष्ठति, एवं साष्टांग प्रणिपात कालेपि भूमौ समस्तं शरीरं लग्नं वर्तते। यः प्रणमति कस्मैचित् देवतायै भवतु, पूज्यजनाय पूज्यचरणाय वा भवतु, तदानीं तस्य समस्तं शरीरं भूमौ संलग्नं विद्यते। आभूमि प्रणामः इति कथ्यते। अयमेव अत्र दण्डवत् प्रणामः। नमस्कृत्य प्रत्युद्गम्य दण्डवत् भक्ति संयुतः तथा स्वर्णपात्रेण पानीयम् आनिनायाशु जानकी। रामचन्द्र तस्मै महाभागाय मुनिसत्तमाय वसिष्ठाय प्रणामं निवेदितवान्। इद जानकी रामदूहिता, राम भार्या जानकी किं कृतवान्? तस्य महाभागस्य वसिष्ठस्य वसिष्ठाय तस्मै वसिष्ठाय निवेदनाय पानीयम् आनिनाय आशु शीघ्रमेव। जानकी रामभार्या जानकी शीघ्रमेव पानीयम् आनिनाय आनीतवान्। आशु आशु नाम शीघ्रं। कथम् आनीतवान्? स्वर्णपात्रेण कनकमय पात्रेण पानीयम् आनीतवान् तस्मै सम्प्रदानाय। रत्नासने समावेश्य पादौ प्रक्षाल्य भक्तितः तदपः शिरसा धृत्वा सीतया सह राघवः धन्योऽस्मि इत्यब्रवीत् रामस्तव पादाम्बुजधारणात्। अत्र तु विंशः श्लोकः। रत्नासने समाविश्य पादौ प्रक्षाल्य भक्तितः तदपः शिरसा धृत्वा सीतया सह राघवः। विंशति श्लोके यदस्ति तस्य तु अन्वयः परस्मिन् एकविंश श्लोके यदस्ति तेन सह। संपूर्ण भावस्य पूर्णता न संपादिता न जाता। अत्र विंश श्लोके संख्यके श्लोके तत्र किमुच्यते? रत्नासने समावेश्य, रत्नासने तं समावेश्य तं वसिष्ठं समावेश्य। अत्र नीच प्रत्ययस्य प्रयोगः सर्वैव अवगच्छन्ति। स स्वयं उपविष्टः। आदौ तु स अनुरुद्धः सन्, रामचन्द्रेण अनुरुद्धः सन् स तत्र उपविष्टः। अतएव अत्र समावेश्य नीच प्रत्ययस्य प्रयोगः। समावेश्य रत्नासने यदा रामचन्द्रेण अनुरुद्धः सन् स वसिष्ठः आसनं स्वीकृतवान्, रत्नासनं स्वीकृतवान्। तदनन्तरं भक्तितः पादौ प्रक्षाल्य भक्तियुक्तः सन् श्रीरामचन्द्रः तस्य वसिष्ठस्य पादप्रक्षालनं कृतवान्। इयमेव अस्माकं भारतीय परम्परा, सनातन परम्परा। यदा कश्चन महाजनः समागच्छति पाद्य अर्घादिद्वारा तस्य समादरः विधातव्यः। अत्रापि दृश्यते आदौ पानीयं तस्मै प्रदत्तं, तदनन्तरं तस्य पादप्रक्षालनम् इदानीं विधीयते तेन रामचन्द्रेण। पादौ प्रक्षाल्य भक्तितः तदपः शिरसा धृत्वा सीतया सह राघवः। राघवः तदपः पादप्रक्षालनं दतम्। जलेन पादप्रक्षालनं कृतवान् राघवः स रामचन्द्रः। इदानीं तत् पादप्रक्षालनोदकं तच्चरणामृतं
किं कृतवान् शिरसा धृत्वा शिरसा मस्तकेन धृत्वा धन्योऽस्मीति अब्रवीत्। स राम उक्तवान् तस्मै वसिष्ठम् उद्दिश्य यत् भवतां पादोदकं शिरसा धृत्वा अहं धन्यः सञ्जातः। यत् भवान् साक्षात् अस्माकम् आचार्यः, अस्माकं कुलपुरोहितः, ब्रह्मविद् वरिष्ठः, बहूनां वेदमन्त्राणां द्रष्टा महर्षि। अतएव तत्त्वदर्शिनः भवतः पादोदकं शिरसा धृत्वा मम जन्म सफलं जातम्, अहं धन्य सञ्जातः। तो धन्योऽस्मि इति अब्रवीद् राम स्तव पादाम्बुजधारणात्। तव पादाम्बुजधारणात्, पादाम्बुधारणात् न तु पादाम्बुज, पादाम्बुधारणात्, पादजलधारणात्, पादोदकधारणात् अहं धन्योऽस्मि। रामेणैव मुक्तस्तु प्रहसन् मुनिरब्रवीत् त्वत्पादसलिलं धृत्वा धन्योऽभूद् ब्रह्मापि मत्पिता ते हि पादतीर्थहता शुभः। यत् अस्माभिः पूर्वं बहुवारम् आलोचितं यत् एतत्तु अध्यात्मरामायणं, न केवलं रामचन्द्रस्य चरितवर्णनं, परन्तु रामचन्द्रस्य पारमेश्वरं यत् स्वरूपं, वैश्वरं यत् स्वरूपं, तस्यापि अत्र मुख्यतः वर्णनं कृतम्। अस्मादेव कारणात् वाल्मीकि रामायणतः एतद् रामायणं किञ्चित् भिन्नम्। यद्यपि वाल्मीकि रामायणे यदस्ति तदाश्रित्यैव एतद् रामायणं विरचितं, परन्तु अस्मिन् रामायणे रामचन्द्रस्य अध्यात्मं स्वरूपं, पारमेश्वरं स्वरूपं मुख्यतः एव वर्णितम्। श्रीरामकृष्ण कथामृते अस्माभिः दृश्यते बहुत्रैव श्रीरामकृष्ण भगवत्पादैः अध्यात्म रामायणस्य उल्लेखः कृतः। यदा इदानीं स्मर्यते रामकृष्ण कथामृते अस्ति कश्चन उक्तवान् यत् केशवेन आदौ ज्ञानकर्मणः समन्वयः कृतः। केनचित् प्रतापेन अथवा केन प्रतापमजुमदारेण अथवा अन्येन केनचित् उक्तं यत् केशव एव सर्वाग्रगण्यः, तेनैव आदौ ज्ञानकर्मणः समुच्चयः कृतः। श्रुत्वा झटित्येव श्रीरामकृष्णः उक्तवान् तदा अध्यात्मे किमस्ति? अध्यात्मे अपि ज्ञानकर्मणः ज्ञानभक्त्यः समन्वयः उपदिष्टः। बहुकालात् पूर्वमेव अध्यात्मरामायणस्य विरचनं जातम्। तदा अध्यात्मरामायणे एव आदौ प्रथमतः एव ज्ञानभक्त्यः ज्ञानकर्मणश्च समन्वयः संसाधितः। एतत्तु न सत्यं यत् केशवसेन महोदयेन एतत् कृतं प्रथमतः, एतत् न समीचीनम्। एवं श्रीरामकृष्ण कथामृते बहुत्रैव अध्यात्मरामायणस्य उल्लेखो दृश्यते। यतः रामचन्द्रस्य पारमेश्वरं स्वरूपम् अत्र मुख्यतो वर्णितम्। अत्रापि श्रीरामचन्द्रस्य पारमेश्वरं स्वरूपम् उच्यते। यदा स महामुनि वसिष्ठः रामचन्द्रेण सम्मानितः, संवर्धितः, समादृतः, तदानीं वसिष्ठः रामचन्द्रस्य स्वरूपं स्वयं उक्तवान्, स्वयं उद्घाटितवान्। किमुच्यते? कालस्तु प्रायेणपि क्रान्तः अस्माकम्। रामेणैव एवम् उक्तस्तु प्रहसन् मुनिरब्रवीत्। स मुनिः वसिष्ठः प्रहसन् अब्रवीत्। किमुक्तवान्? त्वत्पादसलिलं धृत्वा धन्योऽभूत् गिरिजापतिः। गिरिजापतिः नाम महादेवः। गिरिजापतिः धन्यो अभूत् तत्पादसलिलं धृत्वा। तव पादसलिलं मस्तके अथवा जटाकलापेषु जटासु धृत्वा स गिरिजापतिः धन्यो अभूत्। गिरिजापति गिरिजाया पार्वत्याः पति महादेव धन्यो अभूत्।
एतत्तु पौराणिकम् आख्यानं सर्वैरेव ज्ञायते। गंगा तु आदौ महादेवजटासु एव निपतिता स्वर्गतः। गंगायाः धारात्रयं स्वर्गे मंदाकिनी इति कथ्यते, अत्र तु भागीरथी सुरधुनी इति वर्त्ये, तथा भोगवती इति पाताले कथ्यते। तो यदा गंगा मंदाकिनी वा स्वर्गतः अत्र धरण्याम् अथवा हिमालये धारा गंगा धारा निपतिता, तदा महादेव जटासु एव आदौ सा विधृता। एतत्तु सर्वैव ज्ञायते। एतदेव उक्तं त्वत्पादसलिलं कृत्वा यदा हरिपाद विहारिणी गंगा इति कथ्यते। तत्रापि आख्यानम् अस्ति, पश्चात् तस्य आलोचनं भवेत्। इदानीं तु कालः सम्प्राप्तः एव। अतएव त्वत्पादसलिलं, तव रामचन्द्र विष्णुरूपः एव त्वत्पादसलिलात् समुद्भूता गंगा, आख्यानं तदस्ति। तत्सलिलं धृत्वा, तव पादसलिलं, रामचन्द्रस्य पादसलिलं यदा गंगा हरिपाद विहारिणी गंगे, शंकर भगवत्पादै स्वकृते गंगा स्तोत्रे उक्तं हरिपाद पद्म विहारिणी गंगे, एतदेव अत्र संसूचितं। त्वत्पादसलिलं धृत्वा गिरिजापति धन्य अभूत्, महादेव धन्य अभूत्। अतएव यद्यपि रामचन्द्रेण महामुनि वसिष्ठः प्रशंसितः स्तुतः, परन्तु वसिष्ठ रामचन्द्रस्य पारमेश्वरं स्वरूपं ज्ञातवान्, विज्ञात आसीत्। अस्मादेव कारणात् स रामचन्द्रस्य एतद् वचनं श्रुत्वा रामचन्द्रस्य स्वरूपम् उद्घाटयति। अत्रैव अस्माकं पाठस्य विरामः भवतु। भगवान् श्रीरामचन्द्रः सर्वेषां कल्याणं विदधातु। ॐ रामाय रामचन्द्राय रामभद्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये